श्रीमद्भागवतमहापुराणं चतुर्थस्कन्धः अथ 12ोऽध्यायः நான்காவது ஸ்கந்தம் 12வது அத்தியாயம். துருவன் குபேரனின் அருள் பெறுதலும் விஷ்ணுலோகம் செல்லுதலும். மைத்ரேய உவாச்ச ध्रुवं निवृत्तं प्रतिबुद्ध्य वैशसात् अभेदमन्युं भगवान् धनेश्वरः तद्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽभ्यवदत् कृताञ्जलिं. धनध उवाच भो भोः क्षत्रियधायाद परितुष्टोऽस्मि तेन ग यस्त्वं पितामहादेशात् वैरं दुस्त्यजमत्यजः न भवानवधीत् यक्षान् न यक्षा भ्रातरं तव काल एव हि भूतानां प्रभुरप्ययभावयोः अहं त्वमित्यपार्थादिरज्ञानात् पुरुषस्य हि स्वाप्नी वा भात्य तद्ध्यानाद्यया बन्धविपर्ययौ तद्गच्छद्रुवभद्रं ते भगवन्तं मदोक्षजं सर्वभूतात्मभावेन सर्वभूतात्मविग्रहं भजस्व भजनीयाङ्घ्रिम् अभवाय भवच्छिदं युक्तं विरहितं शक्त्या गुणमय्यात्ममायया वृणीहि कामं नृपयन्मनोगतं मत्तस्त्वमौत्तानपदे विशङ्कितः वरं वरार्होऽम्बुजनाभपादयोरनन्तरं त्वां वयमङ्गशुश्रुम. मैत्रेय उवाच स राजराजेन वराय चोदितो ध्रुवो महाभागवतो महामतिः हरौ सवव्रे अचलितां स्मृतिं यया तरत्ययत्नेन दुरत्ययं तमः तस्य प्रीतेन मनसा तां तद्वैडविडस्ततः पश्यतोऽन्तर्दधे सोऽपि स्वपुरं प्रत्यपद्यत अथा यजत यज्ञेशं क्रतुभिर्भूरि दक्षिणैः द्रव्यक्रिया देवतानां कर्मफलप्रदम् सर्वात्मन्यच्युते सर्वे तीव्रौघां भक्तिमुद्वहन् ददर्शात्मनि भूतेषु तमेवावस्थितं विभुं तमेवं शीलसम्पन्नं ब्रह्मण्यं दीनवत्सलं गोप्तारं धर्मसेतूनां मेनिरेपितरं प्रजाः 36 वर्षसाहस्रं शशासक्षितिमण्डलं भोगैः पुण्यक्षयं कुर्वन् अभोगैरशुभक्षयम् एवं बहुसवं कालं महात्मा विचलेन्द्रियः त्रिवर्गौपैकं नीत्वा पुत्रायादानृपासनं मन्यमान इदं विश्वं मायारचितमात्मनि अविद्यारचितस्वप्नगन्धर्वनकरोपमम् आत्मस्त्र्यपत्यसुहृदो बलमृद्धकोश मन्तःपुरं परिविहार भुवश्चरं याः भूमण्डलं जलधिमेकलमाकलय्य कालोपसृष्टमिति सप्रययौ विशालां तस्यां विशुद्धकरणः शिववार्विगाह्य बध्वासनं जितमरुन्मनसा हृताक्षः स्थूले दधार भगवत्प्रतिरूपयेतत् ध्यायंस्तदव्यवहितो व्यसृजत्समाधौ भक्तिं हरौ भगवती प्रवहन्न जश्रम् आनन्दबाष्पकलया मुहुरर्ध्यमानः
विक्लिद्यमानहृदयः पुलकाचिताङ्गो नात्मानमस्मरदसाविति मुक्तलिङ्गः सददर्श विमानाग्र्यं नभसोऽवदरद्रुवः विभ्राजयद्दशदिशो राकापतिमिवोदितं तत्रानुदेवप्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणाम्बुजेक्षणौ स्थितावष्टभ्यगदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ विज्ञायतावुत्तमगायकिङ्करा वभ्युत्थितः साध्वसविस्मृतक्रमः ननामनामानि गृह्णन्मदुद्विषः पार्षत्प्रधानाविति संहताञ्जलिः तं कृष्णपादाभिनिविष्टचेतसं बद्धाञ्जलिं प्रश्रयनम्रकन्दरं सुनन्दनन्दा उपसृत्य सस्मितं प्रत्यूचतुः पुष्करनाभसम्मतौ सुनन्दनन्दा ऊचतुः भो भो राजन् सुभद्रं ते वाचं नो अवहितः शृणु यः पञ्चवर्षस्तपसा भवान् देवमतीतृपत् तस्याखिलजगत्तातुरावां देवस्य शार्गिणः पार्षदाविह सम्प्राप्तौ नेतुं त्वां भगवत्पदं सुदुर्जयं विष्णुपदं जितं त्वया यत्सूरयो प्राप्य विचक्षते परम् आतिष्ठतच्चन्द्रदिवाकरादयो ग्रहर्क्षताराः परियन्ति दक्षिणम् अनास्तितं ते पितृभिरन्यैरप्यङ्गकर्हिचित् आतिष्ठ जगतां वन्द्यं तद्विष्णोः परमं पदम् एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितमायुष्मन्नधिरोढुं त्वमर्हसि मैत्रेय उवाच निशम्य वैकुण्ठनियोज्य मुख्ययोर्मधुच्युतं वाचमुरुक्रमप्रियः कृताभिषेककृतनित्यमङ्गलो मुनीन् प्रणम्याशिषमभ्यवादयत् परित्याभ्यर्च्य धिष्ण्याग्र्यं पार्षदावभिवन्द्य च येष तदधिष्ठातुं विप्रद्रूपं हिरण्मयं तदोत्थानपदः पुत्रो ददर्शान्तकमागतं मृत्योर्मूर्ध्निपदं दत्त्वा आरुरोहाद्भुतं गृहं तदा दुन्दुभयो नेदुर्मृदङ्गपणवादयः गन्धर्व्यमुख्याः प्रजुगुः पेतुः कुसुमवृष्टयः स च स्वर्लोकमारोक्ष्यन् सुनीतिं जननीं ध्रुवः अन्वस्मरदगं हित्वा दीनां यास्ये त्रिविष्टपम् इति व्यवसितं तस्य व्यवसाय सुरोत्तमौ दर्शयामास दुर्देवीं पुरोयानेन गच्छति तत्र प्रशंसद्भिः पतिवैमानिकैः सुरैः अवकीर्यमानो ददृशे कुसुमैः क्रमशो ग्रहान् त्रिलोकीं देवयानेन सोऽतिव्रज्य मुनीनपि परस्ताद्यद्ध्रुवगतिर्विष्णोः पदमताभ्यगात् यत्प्राजमानं स्वरुचैव सर्वतो लोकास्त्रयो ह्यनुविभ्राजन्त एते यन्नाव्रजञ्जन्दुषु येन नुग्रहा व्रजन्ति भद्राणि चरन्ति ये निशं शान्ताः समदृशः शुद्धाः सर्वभूतानुरञ्जनाः यान्त्यञ्जसाच्युतपदम् अच्युतप्रियबान्धवाः युत्युत्थानपदः पुत्रो ध्रुवः कृष्णपरायणः अभूत्रयाणां लोकानां चूडामणिरिवामलः
गम्भीरवेगो निमिषं ज्योतिषां चक्रमाहितं यस्मिन् भ्रमति कौरव्यमेढ्यामिव गवां गणः महिमानं विलोक्यास्य नारदो भगवान् ऋषिः आतोध्यं विदुदन् श्लोकान् सत्रे गायत् प्रचेतसां नारद उवाच नूनं सुनीते पदि देवतायास्तपप्रभावस्य सुतस्य तां गतिं दृष्ट्वाभ्युपायानपि वेदवादिनो नैवादिगन्तुं प्रभवन्ति किं नृपाः यः पञ्चवर्षो गुरुदारवाक्षरैर्भिन्नेन यातो हृदयेन दूयता वनं मदादेशकरोजितं प्रभुं जिगाय तद्भक्तगुणैः पराजितं यः क्षत्रबन्धुर्भुवि तस्याधिरूढं मन्वारुरुक्षेदभिवर्षभूगैः षट्पञ्चवर्षो यदहोभिरल्पैः प्रसाद्य वैकुण्ठमवाप तत्पदं मैत्रेय उवाच एतत्ते विहितं सर्वं यत्पृष्टोऽहमिह त्वया ध्रुवस्योद्धाम यशसश्चरितं सम्मतं सतां धन्यं यशस्यमायुष्यं पुण्यं स्वस्त्ययनं महत् स्वर्ग्यं द्रव्यं सौमनस्यं प्रशस्यमगमर्शनम् श्रुत्वैतच्छ्रद्धया भीक्ष्णम् अच्युतप्रियचेष्टितं भवेद्भक्तिर्भगवती यया स्यात् क्लेशसंक्षयः महत्त्वमिच्छतां तीर्थं श्रोतुशीलादयो गुणाः यत्र तेजस्तदिच्छूनां मानो यत्र मनस्विनां प्रयतः कीर्तयेत् प्रातः समवायेद्विजन्मनां सायं च पुण्यश्लोकस्य ध्रुवस्य चरितं महत् पौर्णमास्यां शिनीवाल्यां द्वादश्यां श्रवणे तव दिनक्षये व्यतिपाते सङ्ग्रमेर्गतिनेऽपि वा श्रावये श्रद्ददानानां तीर्थपादपदाश्रयः नीचं सन्तुष्ट इति सिद्ध्यति ज्ञानमज्ञाततत्त्वाय यो तद्यात् सत्पथेऽमृतं कृपालो दीननाथस्य देवास्तस्यानुगृह्णते इदं मया देभिहितं कुरुद्वः ध्रुवस्य विख्यातविशुद्धकर्मणः हित्वा बगः क्रीडनकानि मातोर्गृहं च विष्णुं शरणं यो जगाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरितं नाम 12ोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।